विप्रदोषविशेष प्रदोषविशेषप्रदोषस्तोत्र श्रीगणेशाय नमः जय देव जगन्नाथ जय शङ्कर शाश्वत जय सर्वसुराध्यक्ष जय सर्वसुरार्चित जय सर्वगुणातीत जय सर्ववरप्रद जय नित्यनिराधार जय विश्वम्भरव्यय जय विश्वेकवन्देश जय नागेन्द्रभूषण जय गौरीपतेशम्भो जय चन्द्रार्धशेखर जय जय जयानन्द जया गुणाश्रय जय भद्रविरूपाक्ष जय चिंत्य निरंजन जय नाथ कृपासि जय भक्तार्तिभञ्जन जय दुस्तर संसार सागरोत्तारणप्रभो प्रसीद मे महादेव संसारार्तस्य खिद्यता सर्वपापक्षयं कृत्वा रक्ष मां परमेश्वर महादारिद्र्यमग्नस्य महापापहतस्य च महाशोकनिविष्टस्य महारोगातुरस्य च ऋणभारपरीतस्य दह्यमानस्य कर्मभिः गृहे प्रपीड्यमानस्य प्रसीद मम शङ्कर दरिद्रः प्रार्थयेद्देवं प्रदोषे गिरिजापतिम् अर्थाढ्यो वाथ राजा वा प्रार्थयेद्देवमीश्वरं दीर्घमायुसदारोग्यं कोशवृद्धिर्वलोन्नतिः मम स्तु नित्यमानन्दा प्रसादात्तवशङ्कर शत्रुवसंशयं यान्तु प्रसीदन्तु मम प्रजा नश्यन्तु तस्य वोराष्ट्रे जनाः सन्तु निरापदाः दुर्भिक्षमरिसन्तापा क्षमं यान्तु महीतले सर्वसस्य समृद्धिश्च भूयात् सुखमया दिशः